नमस्तुते वैनतेय सोमं बेव पुत्रः सोमं धनस्य सोमिनो मत्स्यस्य धातु सोमने नक्रोदो नवाच्छर्यो नलो भोनासु भावते भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तजमेत्सदात् वरुषन्तु ते दिवाप्रस्य विद्युतः रोहन्तु सर्वबीजान्यवान् ब्रह्मद्विषोदिः पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मधराय यदाक्षे विश्वप्रिये विष्णुनुकूल तत्पाद पद्मं अकुंकुमది కుంకుమ పోసిన మోడ అక్కడ గిన్నెల विश्वप्रिये विष्णुनुकूल तत्पाद पद्मं मय सन्निधस्वः यादा पद्मासनस्था विपुलकचित्तति पद्मपत्र यदाक्षे गंभीरावस्तनाविस्तन भरनमदा शुभ्रमस्तोत्रयात् लक्ष्मी दिव्यैर्गजेन्द्रियैर्मनखनगचिते स्नापिता हेमकुम्भैः नित्यं स पद्महस्ता मम वसतिगृहः सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रातनयः श्रीरङ्गदामेश्वरे दासीमोदसमस्तदेवनितः नौकैकदीपाङ्कुरः श्रीमन्मन्दकटाक्षलब्धविभव